मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाङ्ख्यं तदेव सकवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणाद्रक्षतु मे हरिः आकाशराट्सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमोपायाद्येहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गलाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु ययेतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः इति मार्कण्डेयकृत श्रीवेङ्कटेश्वरवज्रकवचस्तोत्रम्। अहोबिलं नारसिंहं गत्वा रामः प्रतापवान् नमस्कृत्वा श्रीनृसिंहम् अस्तौषीत्कमलापतिम् गोविन्द केशव जनार्दन वासुदेव विश्वेश विश्वमधुसूदन विश्वरूप श्रीपद्मनाभ पुरुषोत्तम पुष्कराक्ष नारायणाच्युत नृसिंह नमो नमस्ते देवाः समस्ताः खलु योगिमुख्याः गन्धर्वविद्याधर किन्नराश्च यत्पादमूलं सततं नमन्ति तं नारसिंहं शरणं गतोऽस्मि वेदान् समस्तान् खलु शास्त्रगर्भान् विद्याबले कीर्तिमतीं च लक्ष्मीं यस्य प्रसादात् सततं लभन्ते तं नारसिंहं शरणं गतोऽस्मि ब्रह्मा शिवस्त्वं पुरुषोत्तमश्च नारायणोऽसौ मरुतां पतिश्च चन्द्रार्कवायुवाग्निमरुद्गणश्च त्वमेव तन्त्वां सततं नमोऽस्मि स्वप्नेऽपि नित्यं जगतां त्रयाणां सृष्टा च हन्ता विभुरप्रमेयः त्राता त्वमेकस्त्रिविधो विभिन्नः तं त्वां नृसिंहं सततं नमोऽस्मि।